ॐ हरिः ओं महापुनः तिलकीकरणं कुर्यात्। आदित्या वसवो रुद्रा विश्वे देवामृतगणा तिलकं देव प्रयच्छन्तु धर्मकामार्थसिद्धये। पुनः हस्ते पुष्पाण्यादाय हाथ में पुष्प लेकर के भगवान श्री लक्ष्मी नारायण भगवान का ध्यान करें। हरि ओम। ॐ स्वस्ति न वृद्ध स्वाहा, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति न सारथो अग्नेमे, स्वस्ति नो बृहस्पतिर्दधातु। पयः पृथिव्यां पयो गदेव पयो दिगन्तरिषे पयोधाः पयस्वतेः प्रतिशः सन्तु मह्यं विष्णोरधातमसि विष्णोः सुव्रतः सूरस्य विष्णोः ध्रुवमसि वैष्णवमसि विष्णवे त्वा। अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसुभो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवता इन्द्रो देवता वरुणो देवता देवो शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। सिद्धबुद्धिशक्तिसहिताय श्रीमन्महागणाधिपतये नमः। पुष्प चढ़ा दीजिएगा। पुनः बाएं हाथ में चावल ले, वाम हस्ते चरणमादाय दक्षिण हस्ते जपेदो। ओम श्री महागणाधिपतये नमः। ओम लक्ष्मी नारायणाभ्यां नमः। ओम उमा महेश्वराभ्यां नमः। ओम वाणी हिरण्यगर्भाभ्यां नमः। ओम शशिपुरन्द्राभ्यां नमः। ओम इष्टदेवताभ्यो नमः। ओम कुलदेवताभ्यो नमः। ओम ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो सागरेभ्यो नमः। सप्तसागरेभ्यो नमः। गंगा आदनभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। माता पितृचरणकमलेभ्यो नमः। श्री गुरु चरणकमलेभ्यो नमः। सिद्ध बुद्धि शक्ति सहिताय श्री महागणाधिपतये नमः। चावल सभी चढ़ा दे कलश के पास। पुनः हाथ में पुष्प ले ले, भगवान गणेश जी का स्मरण करे। सुमुख एकदन्तस्य कपिलो गजकर्णिका लम्बोदरस्य विघ्नो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजानना द्वादशैतानि नामानि आवणे चुर्यादपि पूजारम्भे विवाहे च प्रवेशे।